तेजोसि तत्ते प्रयच्छामि तेजस्वदस्तु मे मुखम् तेजस्वच्छिरो अस्तु मे तेजस्वान् विश्वतः प्रत्यङ् तेजसा संपिबृद्धिमा ओजोषि तत्ते प्रयच्छामि ओजस्वदस्तु मे मुखम् ओजस्वच्छिरो अस्तु मे ओजस्वान् विश्वतः प्रत्यङ् ओजसा संविवृद्धिमा पयोषि तत्ते प्रयच्छामि पयस्वदस्तु मे मुखम् पयस्वच्छिरो अस्तु मे पयस्वान् विश्वतः प्रत्यङ् पयसा संविवृद्धिमा आयुरसि तत्ते प्रयच्छामि आयुष्मदस्तु मे मुखम् आयुष्मच्छिरो अस्तु मे आयुष्मान् विश्वतः प्रत्यङ् आयुषा संविवृद्धिमा इममग्न आयुषे वर्चसे कृते पिरगुं रेतो वरुण सोमराजन् मा ते वा आस्मा अजिते शर्म यच्च विश्वे देवाजरदस्थिर्यता सत् आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि यतो वातो मनोजवाः यतः क्षरन्ति सिन्धवः तासां त्वा सर्वासा गुमृचा अभिषिञ्चामि वर्चसा समुद्र इवासि गम्भणा सोमैवास्याभ्यः अग्निरिव विश्वतः प्रत्यङ् सूर्य इव ज्योतिषा विभो अपाङ्यो द्रवणेरसः तमहमस्मामुष्यायणाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपाम्य ऊर्मौरसः तमहमस्मामुष्यायणाय ओजसे वीर्याय गृह्णामि अपाम्यो मध्यचोरसः तमहमस्मामुष्यायणाय पुष्टये प्रजननाय गृह्णामि अपाम्यो यज्ञयोरसः तमहमस्मामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि ॐ शान्ति शान्ति शान्ति।